महोदयं सादरं चरणस्पर्शं कृत्वा ब्रह्मश्री कुमारस्वामिवर्यम् आह्वयामि। अहम् अस्माकं संस्कृतभारती तेलङ्गाणायाः विद्वत्परिषदि प्रमुखः संयोजकः अस्माकं रङ्गि सत्यनारायणवर्यः, तं सविनयं प्रार्थयामि। गुरुवर्यस्य ब्रह्मश्री कुमारस्वामिनः परिचयं कर्तुं प्रार्थयामि। रङ्गि सत्यनारायणवर्यं महोदय स्वागतम्। मां योजयन्तु गीता जयन्ती विद्वत् परिषत् अत्र पुनर्योगः भवति। आम्, इदानीं योजितम्। श्रीमद्भ्यो नमः। तत्र भवद्भ्यः सर्वेभ्यः श्रोतृगणाय च नमः। एवम् अद्य प्रमुखवक्ता अस्माकं गुरुवरेण्याः पंडिताः इति अहं वक्तुमपि असमर्थः, यतोहि ते षट्शास्त्रपण्डिताः। अतः ज्ञानवृद्धाः, वयोवृद्धाः, तपोवृद्धाः तान् अधिकृत्य वक्तुं साहसं कर्तुम् ईहे। तत्र भवन्तः श्रीमन्तः कुमारस्वामिवर्याः मम गुरवः यदा यदा सन्देहाः भवन्ति मादृशाः सहस्रशः जनाः साक्षात् गच्छन्ति अथवा दूरवाण्या सचलभाषामाध्यमेनापि सन्देहनिवृत्तिं करिष्यन्ति। तादृशाः तान् उद्दिश्य किञ्चित् अहं वक्तुकामोऽस्मि। येषां परिचयः एव नावश्यकः, तथापि औपचारिकरूपेण किञ्चित् वक्तव्यमिति कृत्वा अहं वक्तुं साहसं करोमि। कवेः जीवनविशेषाः। अस्य कवेः सम्पूर्णं नाम श्री वेदान्तम् आञ्जनेय कुमारस्वामी इति, कलमनाम पेन्नेम् इति कथ्यते खलु। श्री AKS वेदान्तं। जननतिथिस्तु धातृनाम संवत्सर कार्तिकबहुल पंचमी बुधवासरः। क्रीस्ताब्दे तु 2 डिसेम्बर् 1936 अस्य मासस्य द्वितीयदिनाङ्के तेषां जन्मोत्सवः अभवत्। पुनः एकवारं तान् प्रणम्य अग्रे गच्छामि। जन्मनक्षत्रं पुष्यमी नक्षत्रं, बृहस्पतेः नक्षत्रम्, अतः ते अपि बृहस्पतिसदृशाः। मातापितरौ अस्य महोदयस्य जन्मदातारौ कीर्तिकायौ ब्रह्मश्री वेदान्तं कृष्णमूर्तिः, श्रीमती सौभाग्यमा च। अस्य कवेः जन्मस्थानम् आन्ध्रप्रदेशे कृष्णा जनपदान्तर्गत विजयवाटिका नगरम् अभिजनस्थानं तु कुञ्चवरमिति ग्राम। एतत्तु गुंटूरु जनपदे कोल्लिपर मण्डले अस्ति। वैदुष्यं मातृभाषा तेलुगु एव, किन्तु संस्कृत हिंदी आंग्लभाषास्वपि कृतभूरि परिश्रमाः एते। एतासु चतस्रुषु भाषासु अनेन विरचितैः ग्रन्थैरेव ज्ञातुं शक्यते महोदयं प्रति गुरुपरम्परा विषये। बाल्यादेव प्रतिभासम्पन्नतया ज्ञाननिधिभ्यः महद्भ्यः गुरुभ्यः ज्ञानार्जनम् अकरोत् अयं महोदयः। तेषु प्रमुखाः सन्ति ब्रह्मश्री विष्णुभट्ट रामशेष सोमयाजिनः, ब्रह्मश्री कुप्पा लक्ष्मावधानिनः, ब्रह्मश्री मल्लादि गोपालकृष्ण शर्माणः, ब्रह्मश्री काशावज्जुल आदिनारायण अवधानिनः, ब्रह्मश्री जोन्नलगड्ड विश्वनाथ शास्त्रिणः, ब्रह्मश्री मूल्पूरु सुब्रह्मण्य शास्त्रिणः, ब्रह्मश्री जनस्वामी वेंकटेश्वर शास्त्रिणः, ब्रह्मश्री सूरि रामकोटि शास्त्रिणः। एते सूरि रामकोटि शास्त्रिणः श्रीमन्तः विद्वत्तल्लजाः, राष्ट्रपति सम्मानिताः अपि। ब्रह्मश्री शिष्टि सांबमूर्ति शास्त्रिणः, ब्रह्मश्री वाजपेय याजुल वेंकटेश्वर शास्त्रिणः, ब्रह्मश्री मल्लावजुल सुब्बराम शास्त्रिणः, ब्रह्मश्री श्रीधर जानकी रामయ్య महोदयाः, ब्रह्मश्री अनंतराम शास्त्री घोणेकर्जी, ब्रह्मश्री श्रीमन्तः श्री वेंकट राघवाचार्याः, ब्रह्मश्री आचार्य वेलूरी सुब्बराव महोदयाः, ब्रह्मश्री श्रीमन्तः गोपालस्वामी अय्यंगाराः, ब्रह्मश्री श्रीमन्तः वरदराजाचार्याः, ब्रह्मश्री जोन्नलगड्ड सूर्यनारायण शर्माणः, परमहंस परिव्राजक लक्षेश्वराश्र स्वामिनः आश्रम स्वामी चरणाः, ब्रह्मश्री हरि सांबशिव शास्त्रिणः राष्ट्रपति सम्मानिताः एते अपि। ब्रह्मश्री तोंडिकुल
श्रीनिवासशास्त्रिणः, ब्रह्मश्री ओरुगंटि नीलकण्ठशास्त्रिणः, ब्रह्मश्री आचार्याः BR शर्माणः राष्ट्रपति सम्मानिताः एते। ब्रह्मश्री पोतुकूचि शिवरामशर्माणः एवं ब्रह्मश्री पोचंचर्ल श्रीराममूर्ति महाभागाः, ब्रह्मश्री ER कृष्णशर्माणः, ब्रह्मश्री हरिहरझा महोदयः, ब्रह्मश्री गब्बिट आञ्जनेयशास्त्रिणः एते काशीनगरवासी अस्ति। परिव्राजकाः टेम्बे महास्वामिनः, ब्रह्मश्री कुण्डूरु आञ्जनेयुरु महोदयाः च सन्ति। एतेषां गुरवः एते सर्वे सन्ति। बहवः राष्ट्रपति सम्मानिताः तेभ्यः गुरुभ्यः अधीतवन्तः एते। एवं विद्याध्ययनम् एतेषां तेनालीपट्टणे गवर्नमेंट संस्कृत एंट्रेंस परीक्षाम् उत्तीर्य तालूका उन्नत शालातः 54 ख्रीष्टाब्दे प्रथमश्रेण्याम् SSLC उत्तीर्णाः। विशाखपट्टणस्थ आंध्र विश्वविद्यालयात् 1958 तमे वर्षे साहित्य विद्याप्रवीण कृत्वा सुवर्णपदक अपि अविन्दत्। तिरुपति नगरस्थ राष्ट्रीय संस्कृत विद्यापीठात् 1963 तमे वर्षे शिक्षाशास्त्री प्रशिक्षण परीक्षायां प्रथमं पदं प्राप्य ततः विशाखपट्टणस्थात् आंध्र विश्वविद्यालयात् आंध्र विश्व कला परिषद इति तस्य नाम संस्कृते MA परीक्षाम् उत्तीर्य विश्वविद्यालय स्तरे सर्वप्रथमं स्थानम् अलभत। 1977 तमे वर्षे आत्मदर्शनम् इति शोधग्रन्थं विलिख्य PhD उपाधिमपि अलभत अयं महोदयः। संस्कृताध्यापनं 1958 तः 1963 पर्यन्तं SRMO हाईस्कूल कोरिट्टिपाडु गुंटूरु एवं GMP हाईस्कूल प्रशिक्षण कलाशाला राजमंड्री नगरे अध्यापक वृत्तिम् आरभ्य ततः मानव संसाधन विकास मंत्रालयेन प्रचालिते केंद्रीय विद्यालये 1964 तः 1996 पर्यन्तं 22 वर्षाणि तत्र स्नातकोत्तर शिक्षक रूपेण उपप्राचार्य रूपेण प्राचार्य रूपेण च स्वीयां अध्यापन चातुर्यं प्रदर्शयन् एवं देववाण्याः प्रचारं च अकरोत् अयं महोदयः। अक्षेषु खण्डान्तरेषु अनेकेषु खण्डेषु भूभागे उन्नतस्थानेषु विराजमानाः सन्ति। संस्कृत साहित्य सेवा अस्य महोदयस्य कुशल प्रशासक रूपेण स्वीयां वृत्तिं निर्वहन्नेव अवकाशे लब्धे सति संस्कृतान्ध्र आंग्ल हिंदी भाषासु बह्वीषु साहित्य प्रक्रियासु बहून् ग्रन्थान् अरचयन्। प्रवचन पठुता एवञ्चायं महोदयः यथावकाशम् आध्यात्मिकानि भक्तिभाववर्धकानि प्रवचनानि कुर्वन् जनान् जागृतान् करोति। लब्धपाण्डित्यस्य अस्य भारत भागवत रामायण भगवद्गीतादिषु प्रवचन वैदुष्यं कर्णाकर्णिकया श्रुत्वा सुदूरस्थाः अपि आहूय प्रवचनानि शृण्वन्ति। मधुरा पर्यन्तं ते गमिष्यन्ति। भागवत प्रवचनार्थं नैकवारं ते मधुरामपि गतवन्तः। वृन्दावन मधुरादि नगरेषु यथावकाशम् आहूतः सन् भागवत सप्ताहं तत्रस्थानाम् उपकाराय हिंदी भाषा माध्यमेन कुर्वन् भगवद्भक्तेः प्रचारादिकं करोति। तथैव अधीतिबोध आचरण प्रचारणैः इति वचनञ्च सार्धङ्गं करोति अयं महोदयः। प्रचारमाध्यमैः आकाशवाणी दूरदर्शन पत्रिका सुलेखैः अपि सुरभारत्याः सेवाम् आचरति अयं महोदयः। आकाशवाण्याः भोपाल विशाखपत्तन विजयवाटिका हैदराबाद इत्यादि केन्द्रेभ्यः अस्य कवेः कार्यक्रमाणां बहुवारं प्रसारो जातः। वंशकर्ता ययातिः नामकं नाटकं विद्वद्भिः बहुधा प्रशंसितम्। अस्माकं विद्यालयेष्वपि अस्य नाटकीकरणं मञ्चीकरणम् अभवत्। दूरदर्शने अपि अयं कविः बह्वीषु साहित्यगोष्ठीषु भागम् अवहत्। भारती संवित् मातृविद्या इत्यादिषु पत्रिकासु अस्य कविताः साहित्य निबन्धाश्च प्रकाशिताः। हैदराबाद नगरे ब्राह्मणवाणी इत्याख्यायाः स्थानीय पत्रिकायाः गौरव सम्पादकत्वं वहन् तस्याः उन्नत्यै बहुपकृतवान्। विद्वत्सभासु 1981 तमे वर्षे वाराणस्यां विश्वसंस्कृत सम्मेलने भागम् अवहत् अयं महोदयः। श्री पोतुकूचि सांबशिवरायस्य साहित्य सभासु भागं गृहीतवान्। उस्मानिया विश्वविद्यालयस्य संस्कृत विभागेन प्रचालितासु विविध विद्वद्गोष्ठीषु भागम् अपि अगृह्णात्। राष्ट्रीय विद्या अनुसंधान प्रशिक्षण परिषद NCERT इत्यस्य पाठ्यक्रम निर्माण समितेः गोष्ठीषु भागम् अवहत् अयं महोदयः। हैदराबाद नगरे आंध्रप्रदेश प्राच्य भाषा सम्मेलनेषु द्वैताद्वैत विशिष्टाद्वैत सभासु च
विविध अंशान् अधिकृत्य प्रवचनानि अकरोत्। सत्काराः विजयवाटिकायां ग्लोबल गीता कॉन्फरेंस, हैदराबाद नगरस्थ सुरभारती समितिः, विजयवाटिकास्थं जगन्नाथ पंडित पीठं, बेंगलूरु नगरस्थः सारस्वत महाविद्यालयः, बेंगलूरु नगरस्थ गीता संगीत मंडली, मैसूरु नगरस्थः श्री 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 गणपति सच्चिदानंद आश्रमः इत्यादि संस्थाभिः महता वैभवेन सत्कृतोऽयं कविः बिरुदानि। आंध्रप्रदेशे ओंगोलु नगरस्थ रामलिंगेश्वर पीठेन भारती तीर्थ हंसक बिरुदं प्रदत्तं। साधना साहिती स्रवंती नाम्न्या हैदराबाद नगरस्थया संस्थया भक्ति कविता मत्त कोकिल इत्युपाधिः प्रदत्तः। अयं कविः स्वीये षष्ठी अब्द पूर्ति संदर्भे स्वगुरुचरणैः उभय कवितल्लज इत्याख्यानेन बिरुदेन सत्कृतः। गुरुणा अपि सत्कृताः एतेषां कृतयः अनेन रचिताः बहवः ग्रन्थाः सन्ति। तेषु कतिपयानां ग्रन्थानां नामानि अत्र उल्लेखनं कर्तव्यमेव। शिवमहिम्न स्तोत्रस्य संस्कृत श्लोकेषु संवादः, अस्य अमुं पुस्तकम् अधिकृत्य मया एम्फिल् कृतम्। अस्य महोदयस्य ग्रन्थानामुपरि मया श्री वेङ्कटेश्वर विश्वविद्यालयात् एम्फिल् उपाधिः मयापि प्राप्ता। तत्र एकं पुस्तकमस्ति शिवमहिम्न स्तोत्रस्य संस्कृत श्लोकेषु संवादः, पुष्पदन्तस्य स्तोत्रं, पुष्पदन्तेन रचितं स्तोत्रं, वेदवती विलासः इति अन्यत् महत् काव्यम्। एवं स्वामी सन्निधिः, आत्मदर्शनं, संस्कृते ब्रह्मसूत्राणाम् अन्नं भट्टविरचित मिताक्षरवृत्तिमधिकृत्य प्रणीतः विमर्शानुसन्धान निबन्ध ग्रन्थः। अनेन एव एते PhD प्राप्तवन्तः। TTD द्रव्यसहायेन अस्य ग्रन्थस्य मुद्रापणमपि जातम्। हनुमत् सम्भवम्, वंशकर्ता ययातिः, ययाति महि भर्ता, शिवमहिम्न स्तोत्रमु तेलुगु भाषायां, काल ऑफ द कॉन्सेंसस, लक्ष्मी करुणा लहरी, श्री लहरी कृपा लहरी, मेक संदेशमु, विष्णु सहस्रनाम पद्यमाला, भजन योग विवृत्ति, अंबिका नक्षत्रमाला, पादार विंदमुलु, स्तुति शतकमु, गीता विशेषमुलु, सैलेंट फीचर्स ऑफ हिंदू रिलीजन एंड इंडियन कल्चर, डिस्क्रिप्टिव ग्रामर ऑफ सिंपल संस्कृत, डिस्क्रिप्टिव ग्रामर ऑफ सिंपल संस्कृत इति आंग्ल ग्रंथे यथा आंग्ल भाषा अस्माकं वैदेशिक भाषा नास्ति इति तत्र प्रूफ कुर्वन्तः एते अस्य ग्रन्थस्य उद्घाटनम् अकुर्वन्। तस्य उद्घाटनावसरे मम सौभाग्यम् अत्र वक्तुम् इच्छामि। ग्रन्थस्य आविष्कर्ता समये न आगतवन्तः। तद्दृष्ट्वा एते महोदयाः सभायाम् उपस्थितं माम् आहूय मदीयैः हस्तैः चर्महस्तैः तस्य पुस्तकस्य आविष्करणं कारितवन्तः इति मत्कृते सौभाग्यदायकः विषयः अयम्। कंपैरेटिव ग्रामर ऑफ सिंपल संस्कृत एषः कार्यक्रमः CRPF केन्द्रविद्यालये अभवत् 20 वर्षेभ्यः प्राक्। सदाचार संग्रहः अन्यः ग्रन्थः, श्री मट्टपल्ली लक्ष्मीनरसिंह नक्षत्रमाला इति अपरम् अन्या स्तोत्रमालिका। एवं बहवः ग्रन्थाः एतैः रचिताः सन्ति। मुद्रितानि अमुद्रितानि यन्त्रस्थानि च सन्ति। तेषां विषये वक्तुं समयः अधिकं स्वीकरिष्यति इति मत्वा मनसि समयः मनसि निधाय ध्यानं दत्वा अहम् इदानीम् अत्रैव समापयामि। बहु वक्तव्यं, यदि किञ्चित् वदामश्चेत् अन्यत् बहु विद्यते। यथा अस्माभिः उच्यते खलु यदधीतं तदल्पं, यदध्येयं तद् बहु। श्रीमतां विषये यत् कथितं तदल्पं, यत् कथितव्यं वक्तव्यमस्ति तद् बहु विद्यते इति कृत्वा इदानीम् अहं विरमामि। श्रीमताम् आञ्जनेय कुमारस्वामी वर्याणां शिष्यः रङ्गी सत्यनारायणः। आनन्दवर्य महोदयेभ्यः मैक् ददातु। आगतवन्तः। नमस्ते महोदय, नमस्ते, प्रणमामः। आरम्भं कुर्मः। कुर्वन्तु श्रीमन्तः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः, गुरुः साक्षात् परब्रह्म, तस्मै श्री गुरवे नमः। चतुर्मुखं भोजवानः पुंसोर्मम मानसे रमतां नित्यं सर्वशुक्ला सरस्वती।
उच्चैरस्यति मन्दतामरसतां जाग्रत्कलङ्कैरवध्वंसं हस्तयते जया सुमनसा उल्लासिनी मानसे सृष्टोद्दन्मदनाशनाचिरमला लोकत्रयी दर्शिका सा नेत्रत्रितयैव खण्डपरशोः वाग्देवता जीव्यता। प्रेयांसः श्रोतारः अद्य विलम्बेन आगतोऽस्मि, तथापि मां प्रतीक्षमाणाः भवन्तः उपस्थिताः इति महान् हर्षस्य विषयः। तदर्थं वार्धक्यवशात् लब्धेन गौरवेण आशिषः योजयामि। अत्र साम्प्रतं बहवः सूक्तयः स्मरणपथमायान्ति। सर्वप्रथमं जीवन् भद्राणि पश्यति इति सूक्तिः अस्ति। अपि च बहवः विद्वांसः बहुभ्यः दिनेभ्यः बहूनि प्रवचनानि गीतायाः विषये कुर्वन्, तथापि ममापि अल्पज्ञस्यापि महान् अवसरः दत्तः इति वयम् अमितकुक्षि सन्तोषभरिताः स्मः। अस्य सन्दर्भस्य अनुसारेण भर्तृहरेः सुभाषितमपि स्मृतिमारोहति। पेपस्य पवित्रावपि को गृह्णाति तुल्यं जलम्। तथा च तदनुसारेण सर्वोऽपि जनः यथाशक्ति एव वक्तुं प्रभवति। कुतः न हि सर्वः सर्वं जानाति। अपि च अस्मिन् सन्दर्भे अहं प्रार्थयामि, गुणदोषौ बहु गृह्णन् गुणदोषौ बहु गृह्णन् शिरसा श्लाघ्यते पूर्वं परं कण्ठे नियच्छति इति श्लोकः अस्ति। अपि च विबुधजनुलबलनभिन्नं तकन्नं తెలియవచ్చినంత తేటపరతు ఇది అన్యాసూక్తి। స్మారయేత్తాం న శిక్ష్యేతి అన్యాసూక్తిः अस्ति। अपि च వృద్ధాస్తే న విచారణీయచరితాः इति पादः अस्मान् रक्षति इति मन्ये। अपि च अन्ततो गत्वा वास्तवं ब्रवीमि, स्वाध्यायार्थमः अत्र उपस्थितः न तु युष्माकं लाभाय। यदि विश्वाकमपि लाभः भवेत् तर्हि अहं कृतार्थतरः भविष्यामि। अपि च मया प्रार्थ्यते यत् रोचते तद् ग्राह्यं, यन्न रोचते तत् त्याज्यम् उपविश्य सुखेनैव श्रोतव्यं स्वस्थमानसैः। यथा मत्स्यः जले परया वेगेन निविष्टः भवति, प्रविष्टः भवति, तथा विषयप्रवेशं कर्तुम् इच्छामि। अन्यथा आन्ध्रजामातुः नरेन्द्रगापरे महोदयस्य प्रशंसाम्, अन्येषां रङ्गी सत्यनारायण महोदयानां प्रशंसाम्, अन्येषां प्रशंसां च कुर्वाणाः वयम् अधिकं समयं यापयितुं नेच्छामः। अत्र नवीनः प्रस्तावः अस्माभिः क्रियते। यथा अनुबन्धचतुष्टयम् इति गीतायाः विषये अनुबन्धचतुष्टयः अस्माभिः चिन्तितः। विषयः कः? दुष्टसंहारार्थं कर्मयोगस्य उपयोगः विषयः। दुष्टसंहारार्थं निष्कामकर्मयोगस्य उपयोगः विषयः। प्रयोजनं किं भवति? आगामि कुलक्षय कारण पापभीति निवारणं प्रयोजनं भवति। कुलक्षय प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं अभिमो भवत्युत पतन्ति पितरो शेषां ऋतुपण्डोदकक्रियाः इति पापभीत्या व्यपमानः अर्जुनः निषण्णः भवति, विषण्णः भवति, तदा तस्य पापभीतिनिवारणार्थं श्रीकृष्णः उद्युक्तः भवति। तस्मात् तु मुख्यः विषयः पापभीतिनिवारणम्। अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामीति इति परमप्रयोजनम्। तथा च अधिकारी कः इत्युक्तौ साधनचतुष्टयसम्पत्तिमान् अधिकारी।
साधनचतुष्टये सम्पत्तिमान् अधिकारी भवति। गीताशास्त्रविषये साधनचतुष्टयं किं भवति? यथा अस्माभिः चिन्तितं कर्तव्यधर्मनिष्ठा भवेत्, पापभीतिः भवेत्, शरणागतिः भवेत्, तीव्रजिज्ञासा च अत्यन्तम् आवश्यकी। पुनः पठामः। कर्तव्यधर्मनिष्ठा स्यात्, पापभीतिः भवेत्, शरणागतिम् अवश्यं कुर्यात्, तीव्रजिज्ञासया च भवितव्यम्। एतैः चतुर्भिः साधनैः समन्वितः अधिकारी अत्र सम्बन्धचतुष्टये एकः भवति। अत्र प्रथममेव अन्तिमं श्लोकम् अन्तिमः भवतु न वा, प्रमुखं श्लोकं विचारयामः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। जनाः अतिहेलया स्वेच्छया सन्तुष्टाः सन्तः इमं श्लोकं गायन्ति। मम तु सन्देहः वरीवर्ति, सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, ये सर्वान् धर्मान् परित्यजन्ति दुष्टाः, जाल्माः, असंस्कृताः, व्रात्याः, भ्रष्टाः, ते सर्वे भगवन्तं शरणं गच्छन्ति वा? नैव। सर्वधर्मान् परित्यज्य नाम सर्वेषां धर्माणां हानिः, परित्यागः क्रियते चेत् महत् सुखं भवति सर्वेषां जनानां। तर्हि सर्वेषां दुष्टानां नीचानाम् अपपत्तीनाम् उद्धाराय अहम् आगतोऽस्मि। किं भगवान् तादृशः मूर्खः भवति वा? षोडशाध्याये स्पष्टं वृत्ते, क्षिपाम्यहमसम्भ्रान्त आसुरेष्वेव योनिषु संसारेषु नराधमान् पितान् उच्चैः निन्दति। तस्मात् हेतोः यः अधार्मिकः भवति तस्य उद्धारः कदापि नैव भवति। पुनः उदीरयामः। धर्मार्थकाममोक्षाणां विषयेपि प्रामाणिकः ग्रन्थोऽयं जागर्ति। यथा क्षत्रियस्य धर्मः दुष्टसंहारः, सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् इति प्रथमतः एव ब्रवीति भगवान्। तस्मात् हेतोः धर्मस्य उद्धाराय अयं ग्रन्थः नितान्तम् उपयुज्यते। अर्थः स्वकीयं राज्यं लब्धुं प्रयत्नः अवश्यं करणीयः इति अर्थस्य महत्त्वं ज्ञापयितुमपि अयं ग्रन्थः उत्तमः उपयुज्यते। कामः नाम धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ इत्यत्र कस्याञ्चित् उपनिषदि शङ्करभाष्ये किं लिखितं? कामोऽस्मि नाम कामवान् अस्मि इति। मधुप्रत्ययस्य योजनेन शङ्करभाष्यं रचितं। यः धर्माविरुद्धकामवान् भवति तादृशः जनः अहमस्मि, कामोऽस्मि भरतर्षभ इति भवता प्रोक्तं। तस्मात् कामपुरुषार्थः अपि अत्र स्वीकृतः इति निस्सन्देहं वक्तुं प्रभवामः। मोक्षविषये तत्र सन्देहः एव नास्ति, बहुत्र मोक्षप्रस्तावः अस्ति। अपि च कश्चन श्लोकः स्मर्यते, सन्तति सम्पद् रामायणतः पापविनाशो भारतकथया भक्तिविरक्ती भागवतेन जीवन्मुक्तिः गीताध्ययनात्। तस्मात् हेतोः यः जीवन्मुक्तः स एव गुणातीतः, यः गुणातीतः स एव स्थितप्रज्ञः। आदौ स्थितप्रज्ञस्य निर्वचनं दत्तं श्रीकृष्णपरमात्मना। तस्यैव स्थितप्रज्ञत्वसम्पादनाय मनुष्यः किं कुर्यात्? गुणातीतः भवेत्। तस्मात् आदौ एव कारयति स्त्रीगुण्यविषयवेदान् स्त्रीगुण्यो भवार्जुन इति। एवञ्च चिन्त्यमाने भीतेः अर्जुनस्य उद्धारं कर्तुमेव परिकरं बद्ध्वा भगवान् श्रीकृष्णः तिष्ठति। तस्मात् कुलक्षेकृतं दोषं प्रपश्यद्भिर्जनार्दनादि पापभीत्या सह व्यपमानः निषण्णः भवतु।
तम् उत्थापयितुं भगवान् प्रयत्नं करोति। अन्ततो गत्वा किं ब्रवीति? सर्वधर्मान् परित्यज्य नाम वाराणस्यां मम गुरुपादाः लक्ष्मेश्वर स्वामिनः अवोचन्। अत्र दक्षिणामूर्त्या सर्वधर्मान् परित्यज्य नाम धर्माधर्म विचार विमर्शान् सर्वान् परित्यज्य इत्यर्थः वक्तव्यः, अन्यथा गतिः नास्ति। सुखिनः क्षत्रियाः पार्थलिपुयं लभन्ते यतिमीशं धर्म्याधियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते। एवं परित्राणाय साधूनां विनाशाय दुष्कृतां धर्मसंस्थापनार्थाय गीतोपदेशः क्रियते। तस्मात् हेतोः सर्वधर्मान् परित्यज्य नाम तत्र भाषायाः सौकर्यं चातुर्यम् अभिज्ञाय अस्माभिः निश्चितः अर्थः लब्धव्यः। महता भाग्येन अस्माकं गुरुभिः अयं विषयः उपदिष्टः। अहं त्वा सर्वापेभ्यो मोक्षयिष्यामासुतः सर्ववेदान्तसारः अन्यत्र तिष्ठतु। यदा त्वं मम वचनस्य अनुसारेण युद्धं कर्तुं सन्नद्धः भविष्यसि तस्मादेव हेतोः अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। अयं श्लोकस्य प्रधानार्थः। प्रथमाध्यायस्य अन्तिमे या पापभीतिः बभूव अर्जुनस्य हृदये ताम् अपाकृत्य धैर्यं निबद्धुं अर्जुनस्य प्रोत्साहं कर्तुं भगवान् ब्रवीति अभयस्तं ददाति। अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। ज्ञात्यवधेन या पापभीति जाता ताम् अपकुरुष्व पापभीतिः मा भूतु। यतः त्वं मम वचनस्य अनुसारेण युद्धं करिष्यसि ततो हेतोः तव पापात् मोक्षं कर्तुं मम कर्तव्यं भवति। चेतावान् पापार्थः स्पष्टः भवति अस्मिन् श्लोके। तस्मादेव हेतोः अद्य वयं यथाशक्तिः अध्यायान् समापयितुं यतन्ते। अपि च धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत् सञ्जय इति आरम्भः कृतः। अत्र क्षेत्रशब्दः उपक्रान्तः। क्षेत्रशब्दस्य व्याख्यानं च परस्मात् भविष्यति। तस्मादेव हेतोः यथा यथा वयं चिन्तयामः आरम्भे ये विषयाः सन्ति तेषां विवरणाय अग्रे गत्वा भगवान् अग्रे गत्वा पुनः विचारविमर्शं कृत्वा सम्यक् ज्ञापयति बोधयति। अर्जुनं च उत्थापयति अन्ततो गत्वा। मया कश्चन निबन्धः रचितः शासनप्रणाली। भगवद्गीतायां शासनप्रणाली इति एड्मिनिस्ट्रेशन् अयं च विषयः प्रथम अध्याये पापमेवाश्रयेदस्मान् हत्वेतरानाततायेनः इति सन्दर्भे तत्र याज्ञवल्क्यस्मृतिः उद्धृता कुत्र श्रीधरीये मधुसूदनस्मृति व्याख्याने अन्यत्र च। तत्र किमुक्तम्? अर्थशास्त्रादपि धर्मशास्त्रं बलवत्तरम् इति। अत्र अर्थशास्त्रशब्दस्य मैनेज्मेण्ट् इत्यर्थः रिसल्ट् ओरियेण्टेशन्। धर्मशास्त्रस्य कः अर्थः? एड्मिनिस्ट्रेशन्, डू आर् डै। अतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम्। तस्मात् कौन्तेय युद्धाय कृतनिश्चयः। तमेव अर्थं मनसि कृत्वा भगवान् यथा कथञ्चित् अर्जुनम् उत्थापयितुं बहून् प्रकारान् बहून् उपायान् अवलम्बत। अयं विषयः अस्माभिः न विस्मर्तव्यः। केवलं तमेव विषयं वयं यदि प्रस्तुतुमिच्छामः तर्हि समयः पूर्णतया तत्रैव गच्छति इति कृत्वा तत्र अंशान् स्पृशन्तः वयम् अग्रे चलामः। तथा च अत्र गुडाकेय शब्दः उपयुक्तः। विमर्श नामिका कश्चन पत्रिका चलति राष्ट्रीयसंस्कृतसंस्थान पक्षतः। तत्र तस्यां पत्रिकायां किं लिखितं? सुनिहि इति कश्चन वृक्षः अस्ति। तस्याः नामान्तरं गुडा इति, गुडाका इति च।
तस्य वृक्षस्य पत्राणि वर्तुलानि भवन्ति. ముంగురులు ఉంగరాల చుట్టూ అంటారు తెలుగు భాష. యథా అంగుళీకం భవతి తథా వర్తులాని భవంతి తస్య వృక్షస్య పత్రాణి. గుడాలకావృతం ఇది శ్రీమద్భాగవతే అన్యత్ర వయం అపఠామः. తస్మాత్ గుడాకేశ నామ గుడా నామక వృక్షస్య పత్ర సదృశ కేశవాని అర్థः సమీచీనः. పురాణమిత్యేవ న సాధు సర్వం ఇతి కృత్వా యథా యథోత్తరమునీనాం ప్రామాణ్యం విచార్య నవీనకాలే नवीनसन्दर्भे नवीनार्थाः स्फुरन्ति. न केवलं मम अपि तु मत्सदृशाः मत्तः वर्यांसः विद्वांसः बहवः सन्ति. तेषां रचना तत्र विमर्शपत्रिकायां मया पठिता. तत्र गुडाकेश शब्दस्य अयमर्थः दत्तः, स एव समीचीनतरः इति. यः नवीनविषयः अस्माभिः ज्ञातः तादृशं नवीनविषयम् अहं कस्मात् वयम् अवश्यं प्रस्तोतुमिच्छामः. अपि च सेनयोरभयोर्मध्ये रथं स्थापयमेत्युता यावदेतान् निरीक्षेऽहं युद्धकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे. अत्र द्वेधा अन्वयः भवितुमर्हति. मया सह कैः योद्धव्यम्, मया कैः सह योद्धव्यमिति. मया कैः सह योद्धव्यम्, अहं कान् वीरान् हन्तुम् उद्युक्तः भवितुं शक्नोमि इति पृच्छति वा, अथवा के वीराः मया सह युद्धं कर्तुं सन्नद्धाः भवन्ति इति पृच्छति वा. अस्मिन् प्रश्ने भेदः अस्ति वा न वा? अस्ति. अहं कैः सह योत्स्यामि इति न, के मम सम्मुखे स्थातुं प्रभवन्ति इति अर्जुनः वीरवरः समुचितेन अहङ्कारेण पृच्छति. तस्मात् अस्य स्वारस्यं ज्ञातुमर्हामः. मया सह कैः योद्धव्यम्, धार्तराष्ट्रस्य दुर्मुक्षे योत्स्यमानानेक्ष्यम् एते अत्र समागताः. मया सह योद्धुं के सन्नद्धाः इति तान् द्रष्टुमिच्छामि इति पृच्छति. न तु मया सह न तु अहं कैः सह योद्धुं शक्नोमि इति न पृच्छति. एवञ्च अपि च अग्रे गत्वा स एव पापिष्ठतमो यः कुर्यात् कुलघातनं निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन. हत्रैतान् आततायिनः आततायि वधार्हणः इति मनुस्मृतौ स्पष्टं लिखितं खलु. तर्हि अत्र अस्य वचने शोचनव्याघातः अस्ति. अस्मिन् श्लोके तस्य व्याख्यानम् अवश्यं करणीयं. कतिपयव्याख्यासु अस्य विवरणं न कृतम्. महता दुरदृष्टेन शङ्करभगवत्पादाः अपि अग्रे अचलन्. अत्र किं कः विषयः मुख्यः? पापमेव आश्रयेदस्मान् हत्वैतानादतायिनः आदितायवधे दोषः नास्ति इति मनुस्मृतो यद्यपि प्रोक्तं, तथापि तस्य अपवादशास्त्रं किञ्चिदस्ति. स एव पापिष्ठतमो यः कुर्यात् कुलघातनम् इति सर्वोपरि विषय सर्वोपरि सिद्धान्तः अन्यत्र धर्मशास्त्रे अस्ति. स च अन्यत्र पत्रिकायां मया दृष्टः. इदं मम महाभाग्यं. तद्विदित्वा अर्जुनः आततायिनः यद्यपि एते सन्ति तथापि एतेषां ज्ञातित्वात् कुलनाशः भवति इति कृत्वा तिलतर्पणानि दातुं कोऽपि न अवशिष्यते इति कृत्वा वयमपि तस्य कारणं भवामः इति हेतोः भयेन पापभीत्या वेप्मानः बभूव तत्र भवान् पार्थः. तस्मात् हेतोः अत्र अर्थशास्त्रे उक्तं मेनेज्मेण्ट् इति रिसल्ट् ओरियेण्टेशन् इति. अन्ततो गत्वा यदि पाप्मेव वयम् आश्रयामः कुलक्षयः भविष्यति तर्हि अनेन विधेन किं प्रयोजनमिति अर्थशास्त्रमनुसृत्य अर्जुनः वीरवरः सम्यगेव पृच्छति. अत्र यद्यपि आपाततः शोचनव्याघातः भवति तथापि अस्य समाधानम् एवं करणीयम्. एवञ्च प्रथमाध्याये समाप्य सति
द्वितीयाध्याये साङ्ख्ययोगः उपक्रान्तः। तत्र साङ्ख्ययोगस्य सारांशः कतिपयैः शब्दैरेव वयं कर्तुम् इच्छामः, सारांशं ज्ञापयितुम् इच्छामः। नायं हन्ति न हन्यते, बस्। अत्र प्रधानं वाक्यं किं? नायं हन्ति न हन्यते। यदा भीष्मद्रोणादयः हन्यते, हन्ता कथं भवसि? हन्ता त्वं हन्टर् नान्यो भवितुं शक्नोषि। कस्मात्? नान्यते हन्यते शरीरं हन्यते न तु आत्मा। आत्मा अविनाशी वा इति उपनिषद्वाक्यमस्ति। तस्मात् हेतोः तत्र हृदये कृत्वा भगवान् श्रीकृष्णः अविनाशी वा हरेयमात्मा। कथं? देहाद्भिन्नः अयमात्मा अस्ति, वास्तवभिन्नः यथा देहः इत्यादिकम् उपक्रम्य तत्र भगवान् बीजं समभवत् तस्य वर्णं पश्चात् अन्येषु अध्ययनेषु अनुवर्तते। चत्वारि परिमाणानि यदा जातानि तदा राजेन्द्रप्रसादवीथि, ततः परमेलनन्तरं नेहरूवीथि, तस्मात् परं सुभाषचन्द्रबोसवीथि, एवं बहून् नेतॄन्मानयन्तः ते ग्रामीणाः सन्तोषमविन्दन्। तथैव एकैव विषयः प्रस्तुतः साङ्ख्ययोग नाम्ना, स एव बहुविधैः प्रकारैः अन्येषु अध्यायेषु अनुस्रियते इति चिन्मयानन्दस्वामिनः, चिन्मय मिशन् अधिकारिणः ప్రహసన్నివ విక్రించుతున్నట్టు తక్కువ చేస్తున్నట్టు కాదు. ప్రహసన్ ఇవ, తత్ర ఇవ శబ్దే महत् स्वारस्यमस्ति वेदान्तशास्त्रे। बहुत्र इव शब्दः आवश्यकः भवति उपनिषत्स्वपि। तस्मात् हेतोः वयं स्मारयामः प्रहसन्निव भारत इति। अपि च वयम् एकं विषयं विस्मरामः। गुरुगुणः त्वायि महानुभावान् श्रेयो भोक्तुं भक्ष्यमपि इह लोके अत्वार्थकामास्तु गुरूनेव भुञ्जीय इति प्रश्नः अत्र भवेत् काकुत्स्वरेण। भुञ्जीय भोगान् प्रप्रदितान् काकुत्स्थः अत्र अस्ति इति कुत्रापि व्याख्याने मया न दृष्टम्, अन्यत्र भवेत्। अपि च अग्रे गत्वा द्वितीयाध्यायस्य अर्जुनः तृतीयाध्याये कृष्णं पृच्छति। तत्र प्रश्नं यदि वयं जानीमः तदनन्तरं समाधानं यदि जानीमः तर्हि द्वितीय
श्रूयते वा? महोदय श्रूयते वा? आं श्रूयते। तर्हि अग्रे गच्छामः। श्रूयते। शरीराणि परिच्छिन्नानि सन्ति, तस्मात् हेतोः अस्ति इति अवश्यम् अवगन्तव्यम्। अपि च कश्चन आविष्कारः जातः मम बुद्धौ, उपज्ञा कीदृशी? मातरः स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायेन अनित्याः तान् तितिक्षस्व भारत। वयं सम्यक् अङ्गीकुर्मः यत् शरीराणि अनित्यानि, विभुवनेव शाश्वतः। वासांसि जीर्णानि यथा विहाय भीष्मद्रोणादयः दिवं गमिष्यन्ति। एतैः वचनैः अस्माकम् आश्वासनं नैव भवति। नित्यं सत्यमस्तु तथैव तिष्ठति, शरीराणि नश्यन्ति नश्वराणि इति वेदान्तबोधेन अस्माकम् आश्वासनं न भवति। कस्मात्? अस्माकं सम्बन्धः शरीरैरेव। अस्य पितामहस्य उत्सङ्गे अहं बाल्यकाले अखेलं तानि स्मरणानि मां न त्यजन्ति। तस्मात् हेतोः दुःखहानिः वेदान्तबोधेन नैव शाम्यति इति अर्जुनस्य प्रश्नः भवेत्। तादृशं प्रश्नं स्वयमेव ऊहित्वा भगवान् मातरः स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायेन अनित्याः तान् तितिक्षस्व भारत। अत्र तु अन्यत् समाधानं नास्ति, वेदान्तबोधः नैव उपकरोति। तितिक्षा नाम गुणः अभ्यसनीयः। अतः 12 दिनपर्यन्तं यत् दुःखमस्ति, मासात् पर्यन्तं किञ्चित् किञ्चित् शाम्यति, 6 मासानन्तरम् अपि च शाम्यति, वत्सरानन्तरम् अपगच्छति वा। एवञ्च ततः परं विश्वरामो विस्मरामः इति वचने दोषः अपि नास्ति। तस्मात् भगवान् तम् आश्वासयितुं तस्य मनसि यः प्रश्नः उदेति तं स्वयं ऊहित्वा तस्य समाधानं स्वयमेव करोति। मातरः स्पर्शाः सर्वे क्षणिकाः एव। मातरः स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायेन अनित्याः तान् तितिक्षस्व भारत। तस्मात् हेतोः तितिक्षां विना वेदान्तबोधे सत्यपि दुःखहानिः नैव भवति इति अस्मात् श्लोकात् वयं सम्यक् जानीमः। अपि च नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दुष्प्रान्तः अनयोः तत्त्वदर्शिभिः इति श्लोकात् सांख्ययोगः उपक्रम्यते। तस्यैव दार्ढ्याय अन्यः श्लोकः अत्र दृश्यते। अविनाशी तु तद्विद्धि येन सर्वमिदं ततम्। विनाशमपि यस्यास्य न कश्चित् कर्तुमर्हति। एनं श्लोकमुपादाय वयं इतरसिद्धान्तान् निवारयितुम् इच्छामः। यथा बालगङ्गाधरमहोदयेन गीतारहस्ये विस्पष्टमुक्तं। केचित् अत्र तत्त्वमसीति वाक्यस्य अनुसन्धानं कुर्वन्ति, तत् न सम्भावितुं शक्नोति। तथा हि अस्मिन् 2 अध्याये एव अविनाशी तद्विद्धि तच्छब्दः आगतः। तन्तुपुरुषे प्रथमषट्कं युष्मच्छब्दः शब्दार्थः इति तत्रैव सिद्धान्तहानिः भवति। अपि च अस्माभिः अवश्यम् अविस्मरणीयं विषयं तत्र भवान् बालगङ्गाधरमहोदयः अवोचत्। किमिति? यानि नामानि यानि शीर्षकाणि प्रत्येकम् अध्याये दत्तानि अस्माभिः, तानि मा किं प्रायोवादेन
सम्पूर्णतया तदेव नामधेयम् अनुसन्धाय तदनुसारेणेव भगवान् अत्र उपदिशति इति कदापि नैव चिन्तनीयम् इति अयं प्रधानः विषयः। तस्मात् नामधेयानि भ्रान्तिं जनयन्ति, भ्रान्त्याः अनुसारेण अग्रे चलामः। अपि च भवन्तोऽपि जानन्ति प्रथमषट्कं कर्मषट्कम् इति, द्वितीयषट्कं ज्ञानषट्कम् इति, तृतीयषट्कं भक्तिषट्कम् इति। केचित् वदन्ति द्वितीयषट्कं भक्तिरिति, अन्यत् परं ज्ञानमिति। अयं तु महान् विचित्रः ग्रन्थः। अतः स्वधर्मनिष्ठा अत्यन्तम् आवश्यकी। तस्मात् चातुर्वर्ण्यस्य चातुर्वर्ण्यधर्मस्य परिपालनम् अत्यावश्यकम् इति प्रधानः विषयः अस्मिन् ग्रन्थे इति कृत्वा वयं निबन्धं रचयितुं शक्नुमः। कर्मयोगः एव अत्र श्रेष्ठः इत्यपि कश्चन निबन्धः भवितुं शक्नोति। भक्तियोगः एव वरिष्ठः इत्यपि ज्ञान धर्मशास्त्रस्य परिपालनमेव इति तदेव सत्यं भगवता धर्मशास्त्रमेव बोधितम्। अर्थात् निर्वहणाय क्రైసిస్ మేనేజ్మెంట్ अथवा डिजास्टर मैनेजमेंट पद्धतौ यथा कथञ्चित् तत्र अर्जुनस्य उत्थापनम् अत्यावश्यकं बभूव। तस्मात् चेत् बहुभिः प्रकारैः ये वेदान्तबोधाः धर्म संस्थापनार्थाय संभवामि युगे युगे इति अविस्मरणीयं वचनमेव अस्माभिः चिरस्मरणीयम्। तस्मात् हेतोः अत्र यः विषयः प्रस्तुतः तस्मिन् विषये अग्रे सर्तुं अयं श्लोकः उपदेयते। अविनाशि तद्विद्धि येन सर्वमिदं ततं अत्र तच्छब्दं दृष्ट्वा वयं सन्तुष्टाः स्मः। यतः केवलं त्वं तदसि इति व्याख्यातुमेव उपक्रमः भगवता नैव कृतः। यथा वयम् अध्यापकाः स्मः, लेसन् प्लान् इति कृत्वा मन्त्री कोर्स् इत्यस्य विभजनमपि कृत्वा अग्रे अचलामः। तथा भगवता न किञ्चित् कृतं। यतोहि अग्रे वक्तव्यं विषयं भगवान् परस्तात् वक्ष्यति। यत् परस्तात् उक्तं तस्य पुनः फ्लाश्ब्याक् अस्माभिः करणीयम्। यतोहि समास उक्तं विदुषां लोके समासं व्यासधारणमिति शास्त्रवचनमस्ति। तथैव आङ्ग्लभाषायां सिन्थेसिस् टु अनालिसिस्, एनालिसिस् टु सिन्थेसिस्। एवमेव अस्माभिः पूर्वापरसन्दर्भसंयोजनेन गीतायाः तात्पर्यं बहुधा अवगन्तुं यत्नः करणीयः। अविनाशि तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। तथा हेतोः तथा च वस्तुतः भगवद्गीतायाः उपदेशः छान्दोग्योपनिषदः अनुसारेण चलति। छान्दोग्योपनिषदि घोर अंगिरो महर्षिः वासुदेवस्य गुरुः इति प्रोक्तम्। छान्दोग्योपनिषदि आहार शुद्धौ सत्त्वशुद्धि इत्युक्तम्। अपि च विराग ज्ञान विराग अभ्यास योगः आवश्यकः इत्यपि तत्र मया पठितम्। तस्मात् हेतोः तत्र
ज्ञानस्य विषये के श्लोकाः सन्ति, विरागस्य विषये के श्लोकाः सन्ति, अभ्यासविषये के सन्ति, योगविषये के सन्ति इति विमृश्यमाने कश्चन अपरः ग्रन्थः अपि अस्माभिः रचयितुं शक्यते। एवं विचार्यमाणे सति यदा अयम् अंशयोगः समाप्तिं गच्छति कतिपयैः श्लोकैः, तदनञ्च वयं यद् अशृणुमः यत् स्वप्नजगत् अपि सत्यमेव इति रामानुज स्वामिभिः माधवस्वामिभिश्च सिद्धान्तः प्रतिपादितः इति वयम् उपठामः। अधुना मया पुनः उद्युज्यते अधुनैव तत्र उपक्रमः कृतः सतो उद्युतभावः इति श्लोकं जानन्ति वा रामानुजपादाः? अद्वैतं द्वैतं विशिष्ट अद्वैतमिति नामभिः कलहः न स्यात्। मया पुनः उदीर्यते, वस्तुतः धर्मसंस्थापनार्थाय अवतीर्णः भगवान् केवलं युद्धं कारयितुमेव सर्वान् बोधान् बहुविधान् बोधान् अत्र अस्माकं कृते दत्तवान्। इमं प्रधानं विषयं सर्वेपि विस्मृतवन्तः। तथैव हेतुः शङ्कराचार्यमतं खण्डयितुं रामानुजाः अग्रे चरन्ति। रामानुजं खण्डयितुं बल्लगुण्ड रामराय कविः व्याख्यानं रचयति। तस्य खण्डनं करोति रघुनाथाचार्यः वरङ्गल् मध्ये स्थितः महान् विद्वान्, तस्य खण्डनम् अन्यः करोति। एवं वयं वस्तुतः भगवतः महाकारुण्यं धर्मस्थापनार्थं तस्य अवतारः बहु इति प्रधानं विषयं विस्मृतवन्तः। तत एव हेतोः आचार्याः बहवः सञ्जाताः। यदि आचार्याः बुद्धिमन्तः स्युः तर्हि वयमपि उत्तीर्णाः भविष्यामः। आचार्यं मां विजानीयात् मदभिज्ञं गुरुं शान्तम् इति प्रोच्यते एकादशस्कन्धे। मदभिज्ञं गुरुं शान्तं कुत्र लभ्यते तादृशः गुरुः? गुरवयाः बहवः बभूवुः भारते देशे। तस्मात् हेतोः बहूनि मतानि बहुभिः मताचार्यैः कलुषितं हिन्दुमतं। तस्मादेव हेतोः भगवद्गीता यद्येका आश्रियते सापि गीता सम्यक् दर्शनेन आश्रयणीया। किं तत् सम्यक् दर्शनं? परित्राणाय साधूनां विनाशाय दुष्कृतां धर्मसंस्थापनार्थाय संग्रामयुगे इति श्लोकः एव सर्वप्रधानः। परित्राणाय साधूनां गताः साधवः धर्महानिं न कुर्वन्ति, सर्वधर्म परित्यागं नैव कुर्वन्ति। तस्मात् हेतोः भगवद्गीतायाः सारांशः कुत्र? एड्मिनिस्ट्रेशन् इति विषये एव तस्य सारांशः। अस्माभिः नैव विस्मर्तव्यम्। यदा विस्मरणं जातं कलहः जायते एव। मया कश्चन विषयः प्रसङ्गवशात् आनीतः खलु। स्वप्नजगत् सत्यमिति रामानुज स्वामिनः वचन् इति मया पठितं। माधवः अपि एवमेव। यदि ते सम्यक् जानन्ति नास्तो विद्यते भावः नाभावो विद्यते सतः इति श्लोकं ते कथं ते एवम् अवोचन्? यत् सत्यमस्ति तस्य अभावः कदापि न भवति। यस्य कस्यचित् अभावः दृश्यते तत् सत्यं नैव भवति। एतान् विषयः वेरि सिम्पल्। एवं यदि वयं श्लोकं जानीमः, स्वप्नजगत् जाग्रदवस्थायां नश्यति। तस्मादेव हेतोः तत् सत्यं कथं भवितुमर्हति? अनेनैव प्रमाणेन जागृतेपि स्वप्नकाले नैव तिष्ठति। अनेनैव प्रमाणेन उदाहरणेन जननाद् पूर्वं मरणाद् ऊर्ध्वं स्वप्नकाले सुषुप्तौ मूर्छा सन्दर्भे समाधौ इत्यादिषु बह्वीषु अवस्थासु अहं सुब्बाराव अस्मि रामाराव अस्ति तनयः इति स्पृहा नास्ति। अस्ति वा न वा? नास्ति। षट्सु सप्तसु अवस्थासु यदा त्वम् आत्मानं नामरूपरहितम् अनुभवसि, जागृतावस्था परिकल्पितं कतिपयहोरापरिमितम् अहङ्कारम् अहमस्मि पुरुषः, अहमस्मि ब्राह्मणः, अहमस्मि विद्वान् इति एतादृशं दुरहङ्कारं निष्कारणं मा वह इत्येतावान् सत्यनिष्ठा उपदेशः तत्र भवद्भिः शङ्कराचार्यैः प्रतिपादितः।
तस्मिन् विषये साधु विचिन्त्य सर्वैः शान्तमतिभिः भवितव्यम्। अपि च यथा कथञ्चित् तृतीयाध्यायमपि सङ्ग्रहेण वक्तुं यतिष्यामहे। येनं व्यत्यहन्तारं यस्यैनं मन्यते हतम् भूतो न विजानीत नायं मन्ते न हन्यते। नायं मन्ते न हन्यते इति चतुर्थपादः एकः अलम्। यदि वयं जानीमः एतावत् तर्हि वयं धन्याः स्मः। चक्षुस्तत्र निबध्यते इति रावणासुरः कथयति सुन्दरकाण्डे। यत्र यत्र श्लोके दृष्टिः पतति तत्र पदव्याख्यानं कर्तुं पदभाष्यं वक्तुं इच्छा जायते। यदि पदभाष्यं भवन्तः जानन्ति केनोपनिषदः शङ्कराचार्य भगवत्पादैः पदभाष्यं वाक्यभाष्यमिति भाष्यद्वयम् अनुगृहीतं। तथा च तत्र कतिपयश्लोकेषु पदभाष्यम् आवश्यकं भवति, अन्यत्र च वाक्यभाष्यं। भावार्थस्य विवरणं गृहीत्वा अग्रे वयं चलामः चेत् सुखं भवत्येव। तथापि गुरूणाम् अनुग्रहेण विबुधजनुलवलनविन्नं तकन्नं ततिलियवच्चनं इति प्रकारेण यत्र नवीनाः अंशाः अस्माभिः सङ्गृहीताः सङ्कलिताः तेषां निवेदनाय वयम् उत्सुकाः भवामः। उदाहरणाय वासांसि जीर्णानि यथा विहाय इमं श्लोकं पठित्वा किं चिन्तयामः? जीर्णानि वासांसि यथा विहाय नाम यथा शरीरणं भवति वृथाः भवन्ति तदैव म्रियन्ते इति। तत्तु न सत्यं, शिशवः म्रियन्ते। तर्हि वासांसि जीर्णानि इति उपमानं कथं घटते इति प्रश्नः उदेति। तस्य च समाधानं दत्तं। जीर्णत्वं नाम प्रारब्धकर्मापेक्षां न तु भौतिकशरीरापेक्षां। भौतिकशरीरं जीर्णं वा न वा इति विचारविमर्शः नैव करणीयः। यथा एष तु उद्देशतः प्रोक्तः इति वदन्ति खलु। तस्मात् प्रायोवादेन वासवजीर्णः यथा प्रायः युद्धाः अवश्यं म्रियेरन् इति कृत्वा वासवजीर्णः यथा विहाय इति उपमानं दत्तं। नैतावता चिन्तने वृथाः एव म्रियन्ते नान्ये इति। तस्मात् वयं पश्यामः अल्पवयस्काः अपि म्रियन्ते एव। तस्मात् जीर्णानि इत्यत्र जातकस्य अनुसारेण प्रारब्धस्य वशात् यत् जीर्णत्वमस्ति तदेव जीर्णत्वं। न तु यथा अक्षिभ्यां दृश्यमानं शरीरं। जातस्य ध्रुवं मृत्यो ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थेन त्वं शोचितुमसि। कश्चित् कृषिवलः माम् अपृच्छत् अस्माकं ग्रामे कुञ्चवलगहरे जातस्य ध्रुवं मृत्युः ध्रुवं जन्म मृतस्य च इति अस्ति खलु। तर्हि मोक्षः नाम किं भवति? कस्य अयं सिद्धान्तः कुत्र गतः इति सः माम् अपृच्छत्। मम विस्मयो जातः। जातस्य ध्रुवं मृत्युः ध्रुवं जन्म मृतस्य च एवं सति जननमरणप्रवाह अङ्गः एव मोक्षः इति यद्वयं ब्रूमः तस्य का गतिः? तदा स्मृतं कृत्वा अहम् अवगच्छम्। प्रसङ्गवशात् आरम्भदशायां यथा कथञ्चित् अर्जुनम् अनुनेतुं भगवता बहवः उपायाः प्रदर्शिताः। तेषु प्रथमः उपायः जातस्य ध्रुवमृत्युः ध्रुवजन्ममृतस्य च इति। न तु वयं परमः चर्मसिद्धान्तः। एवम् अवश्यं विवेचनेन अस्माकं महान् लाभः जायते। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तः अन्येव। भागवते चतुर्थस्कन्धे तत्र पुरञ्जनोपाख्याने अस्ति यहे वसन्तमात्मानं विदाम न ततः परम्। तत्र राजानं ब्रूते सा युवतिः यहे वसन्तमात्मानं विदाम। अस्मिन् क्षणे वयम् अत्र स्मः। एतावद् वयं जानीमः न ततः पूर्वं न वा परम्। एकं वाक्यमलम् अस्माकं वैराग्यबोधाय वयं चिन्तयामो वा न। तस्यैव व्याख्यानम् अत्र भवति। अव्यक्तादीनि भूतानि कस्मात् एतानि शरीराणि आगतानि
मातुः गर्भे वयम् अवसाम ततः पूर्वं कुत्र आस्म देहत्यागानन्तरं कुत्र गमिष्यामः इति वयं यदि चिन्तयामः चेत् भोक्तुमपि इच्छा नैव जायते। अव्यक्तसान्येव तत्र का परिदेव, किन्तु वयं लोकं शाश्वतं मन्यमानाः हेलया सुखेन सन्तोषेण जीवामः। नित्यदुःखपरीतम् इदं जीवनमिति अन्यत्र आगमिष्यति यस्मिन्नेव ग्रन्थे, तथा वयं चिन्तयितुं प्रभवामः। एवञ्च अतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसि महीं तस्मात्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः इति यः उपदेशः कृतः सः अत्यन्तमुपादेयः। युद्धाय तस्य उत्थापनमेव भगवतः परमं ध्येयं लक्ष्यम् आसीत्। तर्हि किं करणीयं? सुखदुःखे स्मे कृत्वा लाभालाभो जयाजौ ततो युद्धा युज्यस्व नैवं पापमवाप्स्यसि। एवञ्च व्यवसायात्मिका बुद्धिः एके कुरु नन्दन बहुशाखाश्च बुद्धयः व्यवसायेन तत्र कथा वर्तते। कश्चित् शृगालः अन्यः मार्जालः द्वौ वार्तालापं कृतः। यदि कश्चित् मृगयुः हन्तकः लुब्धकः यतः आयाति अत्र आयाति तस्मात् वयं कथम् आत्मानं संरक्षेम। तथा जम्बुकः वदति मम सन्निधौ 100 उपायाः सन्ति, दर्शयति। एवं प्रवृत्तुं शक्नोमि, एवं शयितुं शक्नोमि, धावितुं शक्नोमि इत्यादि। मार्जारावती मम निकटे किमपि नास्ति, अहं तु वृक्षस्य उपरि गत्वा पर्णानाम् अन्तः आत्मानं गोपायितुं शक्नोमि इत्येव। अत्रान्तरे लुब्धकः आयातः बाणप्रयोगमपि अकरोत्, शृगालः मृतः। अयञ्च स्मार्जारः आत्मानं रक्षितवान्। तस्मादेव हेतोः व्यवसायात्मिका बुद्धिः निश्चयात्मिका। कथं निश्चयात्मिका? कस्य अस्य कोऽर्थः? श्रुतिविप्रतिपन्ना ते यथा स्थास्यति निश्चला समाधावचला बुद्धिः तथा योगमाप्स्यसि। श्रुतिप्रतिपन्ना ते इत्यत्र कः अर्थः? काम्यकर्मपरायण श्रुतिवाक्यविमुखा सती। काम्यकर्म प्रचोदनं भवति संहिताभागे। तस्मात् हेतोः सेनयागं कुर्यामः वा ज्योतिष्कमे स्वर्गं गमिष्यामः वा इति वयं लोभाकुष्ठचेतसः सत्तः आत्मानं नैव वञ्चयेम। श्रुतिविप्रतिपन्नाते तथा च काम्यकर्म लोलुपत्वं यदा तव बुद्धिः जहाति तदैव आत्मिका बुद्धिः सम्पद्यते। यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि। योगः नाम योगस्य प्रथमम् उपक्रमः अत्रैव कृतः। तदा योगमवाप्स्यसि। अत्र च मम निबन्धः अस्ति खलु, तत्र अस्य विशेषेण उदाहरणानि दत्तानि। व्यवसायात्मिका बुद्धिः अद्यत्वे अस्माकं समाजे कथं परित्यक्ता इदं पुनः पुनः ब्रूमः। किमिति ब्रूमः? भगवद्गीतायां ये श्लोकाः सन्ति आदरणीयाः मार्गदर्शकाः भवन्ति, तान् वयं नैव स्पृशामः। अप्लिकेशन् आफ् नालेड्ज् क्रियायोगे अवतारयितुं नैव शक्नुमः, नैव चिन्तयामः। इयमेव अस्माकं मूर्खता। तदर्थम् अन्यः निबन्धः रचितः, तस्य विनियोगः पश्चात् भूयात्। सर्वेषां निबन्धानाम् पठनेन कालस्य अतिक्रमः भवेत् खलु। तस्मादेव हेतोः एषः ते पीता साङ्ख्ये बुद्धिः योगे त्विमा शृणु। अभावोचिते सताति श्लोकादारभ्य साङ्ख्ययोगः अत्र 39तमे श्लोके समाप्तिं गच्छति। एवञ्च एकस्मिन् अध्याये उक्ताः श्लोकाः कथम् इतरेषु विद्यमानैः श्लोकैः सम्बद्धाः इति मया बहुत्र
उल्लेखनं कृतम् अथो रेखाङ्कितः कृतः तस्माद्देव हेतोः त्रैगुण्यविषया वेदा निश्चये गुण्यो भवार्जुन यद्वन्द्वः नित्यसत्तस्थः निर्योगक्षेमात्मान् त्रैगुण्यविषया वेदाः इति वचनं सार्थकयितुम् अथवा सम्यक् ज्ञापयितुमेव तत्र गुणत्रयभागयोगः ततः पूर्वं क्षेत्रज्ञभागयोगः आगतो इति वयं चिन्तयामः। अपि च सर्वोपनिषदो गावो गोपालनिन्दनः अस्य उदाहरणत्वेन किं जगदागतं यावदपाने सर्वतः सम्पृतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः इति श्लोकस्य उदाहरणत्वं वयं सम्यक् जानीमः। अत्र यान् लघुः विषयः अस्माकं बुद्धौ आरोढुमर्हति। कथम् उदपाने सत्यपि यदा मया पूर्वम् उक्तं खलु कूपे पश्य भजमानतः विकटो गृह्णाति तुल्यञ्जनम् उदपाने यावान् प्रयोजनविशेषः तव अस्ति तत्र कूपे गत्वापि तावन् मात्रमेव जलं त्वं लब्धुमर्हसि। तस्मादेव हेतोः सर्वोपनिषदो गावो गोपालनन्दनः इति श्लोकस्य मूलभूतासु अयं श्लोकः इति वयं चिन्तयामः। तस्मादेव हेतोः सर्ववेदान्तसारः द्वितीयाध्याये जगतः इति जनाः वदन्ति तत्तु सत्यमेव। एवञ्च योगस्थः कुरु कर्माणि कर्मण्येवाधिकारस्ते बहवः रुचिराः श्लोकाः सन्ति यत् पूर्वमुक्तं पदभाष्यं करणीयमत्र तथा श्लोकभाष्यम् परं तृतीयाध्याये अत्र कर्मयोगः इत्येव नामधेयं खलु कुत्रचित् आत्माबोधयोगः कर्मयोगान्तर्गतः योगे विधिरपि निष्काम कर्म प्रवणा प्रवृत्तिविषयभूता भवेद्वा अर्जुनस्य विषये तात्कालिकतया निष्काम कर्मयोगः प्रवृत्तिरित्युक्तम्। अत्र प्रमाणं नारायणीयं नाम शान्तिपर्वणि कश्चन भागः अस्ति। स च प्रस्तावः तिलकमहोदयेन गीतारहस्ये प्रतिपादितः। तस्मात् यः निष्कामकर्मयोगः प्रतिपाद्यते गीतायां सः प्रवृत्तिमार्गत्वेन तात्कालिकतया गौणवृत्त्या उच्यते। यतः संन्यासाश्रमः अन्यः संन्यासयोगः अन्यः। तस्मात् हेतोः एतयोः विभागम् अभिजानन् अर्जुनः पञ्चमाध्याये तृतीयाध्याये इति प्रश्नं करोति। तयोः प्रश्नयोः समाधानाय वयं यतिष्यामहे। अधुना एका होरा समाप्ता इति कृत्वा आयासं परिहर्तुं वयं मम वाण्याः विश्रान्तिं दातुमिच्छामः। स्वस्ति प्रजाभ्यः परिपालयन्ताम्। यदि प्रश्नाः सन्ति मम फोन् नम्बर् गृह्यताम्। अवश्यं दूरवाण्या मया सह सम्भाषणं कर्तुम् अर्हन्ति। यतोहि एकहोरापर्यन्तं भाषणानन्तरम् आयासः जायते। तथापि प्रश्नान् श्रोतुमिच्छामि।
वक्तारं पृच्छकं श्रोतॄन् दत्त्वा दशरीरं यथा इति भागवते उक्तं। पृच्छकां विना गोष्ठी नैव सफला भवति। भवतु यः कश्चित् प्रश्नं कुर्यात् वा? महोदय धन्यवादाः। वयं तु अदृष्टवन्तः इति वदामि। अस्माकं अध्यक्षवर्यः नरेन्द्र काप्रे वर्यः तत्र उपस्थिताः सन्ति। अस्माकं संस्कृतभारती पक्षतः प्रतिस्पन्दनं कर्तुं महोदयं प्रार्थयामि। महोदय तत्र अस्ति चेत्, अवकाशः अस्ति चेत् महोदय कृपया प्रतिस्पन्दनं ददातु। तदनन्तरं प्रश्नोत्तरकालांशः वयं चालयामः। मम सन्देहः एकः अस्ति महोदय, एकं निमेषं। नरेन्द्र काप्रे वर्यः प्रतिस्पन्दनं ददाति, तदनन्तरम् अवश्यं कुर्मः। तथास्तु। महेश्वर प्रसाद महोदय वा? महेश्वर प्रसाद महोदय काशीनाथ। अमेरिकादेशात्। आम्, नमस्ते ब्रह्म, नमस्ते। महेश्वर प्रसाद इति ब्रुवन्ति सुहृज्जनाः। अहं प्रस्तुतं न्यूजर्सी नगरतः वदामि। महोदय, अध्यक्षवर्यः अत्र वक्तुमिच्छन्ति। स्वागतं। हरि ओम्। आनंद महोदय श्रूयते महोदय? अद्याहं कार्यव्यग्रः। एवं वा? श्रीगुरुभ्यो नमः। तथास्तु। वर्धताम् अभिवर्धताम्। श्वः अहं वक्ष्यामि। तथास्तु। अग्रे नयन्तु। धन्यवादः। अस्तु महोदय, धन्यवादः। जयतु भारतं, जयतु संस्कृतम्। विलम्बः जातः इत्यहं मन्ये। शीघ्रं अत्र महेश्वर प्रसाद काशीनाथनि वर्यः प्रप्रथमम् अन्तिमं च प्रश्नं पृच्छन्तु महोदय। अन्म्यूट् करोतु कृपया। मौनं त्यजतु महोदय, मौनं त्यजतु। महेश्वर श्रोतुमिच्छामि। महेश्वर श्रोतुं अष्टादशोऽध्याये 67 श्लोकम् अधिकृत्य भवता यदुक्तं युक्तमुक्तं सुष्ठुः अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। अत्र मम सन्देहः, पंचमे अध्याये संन्यासयोगे 15तम श्लोकः मम स्मृति पदे आयाति। आदत्ते कस्यचित् पापं न चैव सुकृतं विभुः। अत्र कांट्रडिक्शन अस्ति, विरोधाभासी उच्यते खलु। अत्र विरोधं कथं विवृतं करवामः इति मम सन्देहः। अपेक्षे लोकः भवता भवान् विवरणं यथाशक्ति। यतोहि प्रश्नोपनिषदि पिप्पलादः महर्षि ब्रूते एकं संवत्सरं गुरुकुले वासं कृत्वा पुनः आयात समाधानं यदि ज्ञास्यामि तर्हि वक्ष्यामि इति सः वदति। मयि सर्वः सर्वं जानाति इति कृत्वा अस्माभिः सन्तोष्टव्यम्। अपि च मया एवम् उच्यते, अद्वैत वेदांत सरणिः सर्वदा शोचनव्याधवत् चलति।
अत्र श्रूयताम् अत्र यः श्लोकः भवता प्रोक्तः सः అయ్యా మీ ఫోన్ నంబర్ నాకు ఇస్తే 1 సంవత్సర పర్యంతం మనం మాట్లాడుకుందాం. అయ్యా మీకు పంపిస్తాను నేను. శుభం, థ్యాంక్ యూ. చాలా సంతోషమైంది, బాగా మాట్లాడారు. ఇటువంటి మహనీయులు అందరికీ పనికొస్తుంది. అసలు ప్రపంచంలో లేరు ఇప్పుడు ఇటువంటి సందేహాలు తీర్చేటువంటి మహర్షులు, నిజంగా తపోధనులు. చాలా సంతోషం అయింది నాకు వినటానికి. కానీ సందేహం చెప్తారని కూడా నాకు తెలుసు, అది చిత్రం. ఎందుకంటే 170 లైన్లు సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ శంకర భాష్యం. ఏం అసలు 15,000 వర్డ్స్ తోటి ఉన్నది, 170 లైన్స్. అది చాలా పెద్ద భాష్యం అది. తర్వాత ఈ అధ్యాయంలో 5వ అధ్యాయంలో ఎందుకని ఇలా చెప్పారు అని ఎప్పటికప్పుడు నాకు సందేహం వస్తూ ఉంటుంది. మీలాంటి విద్వజ్జనుల వల్ల తెలుసుకుందాము, పెద్దల వల్ల తెలుసుకుందామని అడిగాను, సాహసించాను. మనం మాట్లాడుకుందాం. సమాధానం అయిందా? అవలేదుగా. ఉంది ఇంకా సందేహం ఉండదు. ఎన్నో శ్లోకం ఉండదు. 15వ శ్లోకమా? 15 5లో నా దత్తే కస్యచిత్ పాపం. 5లో 15. ఒక చోట సుకృతం విభు నీ పాపాలతోటి నాకు సంబంధం లేదన్నాడు. లాస్ట్ లోకి వచ్చి అహంపా సర్వ పాపేభ్యో మోక్షయిష్యామి అంటున్నాడు. క్షమా వ్యాఖ్యే అత్ర విలంబః జాతః పాపం నచేయు సుకృతం అజ్ఞానే నావృతం జ్ఞానం తేన ముహ్యంతి జంతవః. సమాధానం అక్కడ కదండి. అజ్ఞానేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవః అని సమాధానం అక్కడ చెప్పేస్తున్నాడు. అడగండి, వినిపిస్తుందా? వినిపిస్తుందా? వినిపిస్తుంది. ఇప్పుడు చేస్తుంది. సర్వధర్మాన్ని పరిత్యజ అనే శ్లోకానికి దీనికి సంబంధం లేదు. సర్వధర్మాన్ని పరిత్యజ అనేది ఆయన పాపభీతి నివారణం కోసం చెప్పాడు. అది అవతల పెట్టండి. ఇక్కడ ఏం చెబుతున్నాడు? నచైవ సుకృతం విభు అన్నాడు. విభు అనే పదానికి ఏమిటి? వ్యాపకం అని అర్థం. వ్యాపకం అంటే సంఘం. ఆకాశలింగాత్, ఆకాశం ప్రయోగిస్తారు వేదాంత శాస్త్రంలో. ఆకాశ సర్వగత నిత్య. అలాంటి ఆ వ్యాపకమైన మహాపురుషునికి, మా పరమాత్మకు సుకృతము దుష్టము అంటనే అంటావు. నభసి ఘనావళి అంటాడు. యథా నభసి మేఘోఘ. ఆకాశంలో మేఘంలాగా చెడిపోతున్నాయి అనేక శతకోటి బ్రహ్మాండాలన్నీ. అలాంటి వాడి అంటామిటిన అగ్రహారం వాడు. వాడి పేరే అసంగం. అసంగోషయం పురుష. కాబట్టి నచేవ సుకృతం విభు. జీవుడు చేసే సుకృతంతోనూ దుష్కృతంతో నాకు ఏమాత్రం సంబంధం లేదు, నేను ఆకాశం లాంటి వాడని చెబుతున్నాడు శ్లోకంలో. ఆ పంచమాధ్యాయంలో చెప్పినటువంటి వాడేమో విభువు, సర్వాత్మ, ప్రభువు, పరమాత్మ. తర్వాత అక్కడ చెట్టు చివరి సర్వధర్మాన్ని పరిచయం అని చెప్పేది అర్జునుని భీతిని నివారించేయడంతో ఆయన అభయం ఇచ్చాడని ఇక్కడ వ్యాఖ్యానం చేశారు. కాబట్టి ఎన్టీ యొక్క ప్రకరణం సందర్భం వేరు. నేను సమాధానం చెప్పాను అనుకుంటున్నాను. మీరేమనుకుంటున్నారు నాకు తెలియదు. మీరు సమాధానం చెప్పారు. అది దీనికి దానికి సంబంధం లేదట. అది వేరు. ఇక్కడ కేవలం రిటైర్ అయిపోతుంది. సంతోషం అయ్యా. బాగా మాట్లాడుకుందాం మనం రేపు. తప్పకుండా దూరవాణి సంఖ్య రాసుకోండి. చెప్పండి. రేపు గ్రూప్ లో పెట్టేస్తాను, మీకు గ్రూప్ లో పెట్టేస్తాను. నేను అందరికీ వస్తుంది అది. ఆనంద్ కుమార్ వర్య మీరు శాంతి మంత్రేణ సమాపయంతు. అహం గురువర్యస్య దూరవాణి సంఖ్యాం సమూహే స్థాపయిష్యామి. అస్తు. ఇదాनीं శాంతి మంత్రం శ్వः 5 దినాత్మకం భవతి.
गुरुवर्यस्य व्याख्यानम्, अतः चिन्ता मास्तु। सप्तवादने आम् आम् अस्तु। सप्तवादने सार्धसप्तवादने श्वः आरम्भं भविष्यति। अस्तु, शान्तिमन्त्रं पठित्वा समापनं कुर्मः। महोदय, भवतः आज्ञानुसारं शान्तिमन्त्रं पठित्वा समापनं कुर्मः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। स्वस्ति। नमो नमः। ओम